तदुं सपूतमश्नाति सुदितं मातरिश्वना पापमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामात् समर्धयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा अप्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ये देवा यज्ञहनो यज्ञमुषः पृथिव्यामध्यासते अद्यर्मातेभ्यो रक्षतु गच्छेम सुकृतो वयम् आगन्ममित्रा वरुणा वरेण्या रात्रीणां भागो युवयोर्यो अस्ति नाकं गृह्णाना सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवः ये देवा यज्ञहनो यज्ञमुषोऽन्तरिक्षे ध्यासते वायुर्मातेभ्यो रक्षतु गच्छेम सुकृतो वयम् यास्ते रात्रि सवितर्देवयानीरन्तराद्या वा पृथिवी वियन्ति गृहैश्च सर्वैः प्रजयान् वग्रे सुवोरुहानास्तरतारजागुंसि ये देवा यज्ञहनो यज्ञमुषो दिव्यध्यासते सूर्यो मातेभ्यो रक्षतु गच्छेम सुकृतो वयम् येनेन्द्राय समभरः पयागस्युत्तमेन हविषा जातवेदः तेनाग्ने त्वमुतवर्धयेमगं स जाता नागिश्रैष्ठ्य आधेह्येनं यज्ञहनो वै देवा यज्ञमुषः सन्ति त एषु लोकेष्वासत आददाना विमथ्नाना यो ददाति यो यजते तस्य ये देवा यज्ञहनः पृथिव्यामध्यासते ये अन्तरिक्षे ये दिवीत्या हेमानेव लोकागस्तीर्त्वा सगृहः सपशुः सुवर्गं लोकमेत्यपवै सोमेने जानात् देवताश्च यज्ञश्चक्रामन्ति आग्नेयं पञ्चकपालमुदवसानी जन्निर्पपेदग्निः सर्वा देवताः पाङ्क्तो यज्ञो देवताश्चैव यज्ञं चावरुन्धे गायत्रो वा अग्निर्गायत्र छन्दास्तञ्छन्दसा व्यर्थयति यत्पञ्चकपालं करोति अष्टाकपालः कार्यो अष्टाक्षरा गायत्री गायत्रो अग्निर्गायत्र छन्दाः स्वेनैवैनं छन्दसा समर्थयति पङ्क्त्यौ याज्यानुवाक्ये भवतः पान्तो यज्ञस्तेनैव यज्ञान्नैति सूर्यो मा देवो देवेभ्यः पातु वायुरन्तरिक्षाद्यजमानोऽग्निर्मा पातु चक्षुषः सक्षशूष सवितर्विश्वदर्शन एतेभिः सोम नामभिर्विधेमते तेभिः सोम नामभिर्विधेमते अहं परस्तादहमवस्तादहं ज्योतिषापितमो ववार यदन्तरिक्षं तदु मे पिता भूदहगं सूर्यमुभयतो ददर्शाहं भूयासम् उत्तमः समाना समुद्रादान्तरिक्षात् प्रजापतिरुदधिञ्च्यावयातीन्द्रः प्रस्नौतु मरुतो वर्षयन्तून्नं भयपृथिवीं भिन्धीदं दिव्यन्नभः उद्नो दिव्यस्य नो देहीशानो विसृजादृतिम् अशवो वा एते यदादित्य एष रुद्रो यदग्निरोषधीः प्रास्याग्नावादित्यं जुहोति रुद्रादेव पशूनन्तर्दधात्यथो ओषधीष्वेव पशून् प्रतिष्ठापयति कविर्यज्ञस्य वितनोति पन्थान् नाकस्य पृष्ठे अधिरोचने दिवः येन हव्यं वहसि यासि दूत इतः प्रचेता अमुतः सनीयान् यास्ते विश्वाः समिधस्तन्त्यग्नेयाः पृथिव्यां बर्हिषि सूर्येयाः
तास्ते गच्छन्त्वाहुतिं घृतस्य देवायते यजमानाय शर्मा आशासानः सुवीर्यगं राजस्पोषग्स्वश्वियं बृहस्पतिना राजा स्वगाकृतो मह्यं यजमानाय तिष्ठा सन्त्वानह्यामि पयसा घृतेन सन्त्वानह्याम्यप ओषधीभिः सन्त्वानह्यामि प्रजयाः मद्यसादीक्षितासनवो वाजमस्मे प्रैतु ब्रह्मणस्पत्नी वेदिं वर्णेन सीदतु अथाहमनुकामिनी स्वे लोके विशा इह सुप्रजसस्त्वावजगं सुपत्नीरुपसेदिमा अग्ने सपत्नदम्भनमदब्धासो अदाभ्यम् इमं विश्यामि वरुणस्य पाशन्यमबध्नीत सविता सुकेतः धातुश्च योनौ सुकृतस्य लोके स्योनं मे सह पत्या करोमि प्रेह्युदे श्रुतस्य वामीरन्वग्निस्ते ग्रन्नयत्वदितिर्मध्यं ददतागं रुद्रावसृष्टासि युवा नाम मामाहिगुंसीर्वसुभ्यो रुद्रेभ्य आदित्येभ्यो विश्वेभ्यो वो देवेभ्यः पन्नेजनीर्गृह्णामि यज्ञाय वः पन्नेजनीः सादयामि विश्वस्य ते विश्वावतो वृष्णियावतस्तवाग्ने वामीरनुसन्दृशि विश्वारेतागुंसिधिषि यागन् देवान् यज्ञोनि देवीः देवेभ्यो यज्ञमसिषन्नस्मिन् सुन्वति यजमान आशिष स्वाहा कृताः समुद्रेष्ठा गन्धर्वमातिष्ठतानु वातस्य पद्मन्युड ईडिताः षट्कारो वै गायत्र्यै शिरोच्छिनत्तस्यै रसः परापतत् स पृथिवीं प्राविशत् स खदिरोऽभवत् यस्य खादिरस्रुवो भवति छन्दसामेव रसेनावद्यति सरसा अस्याहुतयो भवन्ति तृतीयस्यामितो दिवि सोम आसीत् तं गायत्र्याः रत्तस्य पर्णमच्छिद्यत तत्पर्णो भवत्तत्पर्णस्य पर्णत्वं यस्य पर्णमयी जुहुर्भवति सौम्या अस्याहुतयो भवन्ति जुषन्ते एस्य देवा आहुतिर्देवा वै ब्रह्मण्णवदन्त तत्पर्ण उपाशृणोत् सुश्रवा वै नाम यस्य पर्णमयी जुहुर्भवति न पापग्श्लोकगं शृणोति ब्रह्म वै पर्णो विण्मरुतोऽन्नं विण्मारुतो अश्वत्थो यस्य पर्णमयी जुहुर्भवति आश्वत्थ्युपभृत् ब्रह्मणैवान्नमवरुन्धेथो ब्रह्म एव विश्यद्यूहति राष्ट्रं वै पर्णो विडश्वत्थो यत्पर्णमयी जुहुर्भवत्याश्वत्थ्युपभृत् राष्ट्रमेव विश्यद्यूहति प्रजापतिर्वा अजुहोत् सा यत्राहुतिः प्रत्यतिष्ठत् ततोऽपि कङ्कत उदतिष्ठत् ततः प्रजा असृजत यस्य वै कङ्कती ध्रुवा भवति प्रत्येवास्याहुतयस्तिष्ठन्त्यथो प्रैव जायते एतद्वै सृचागं रूपं यस्यैव गं रूपा सृचो भवन्ति सत्त्वान्येवैनगं रूपाणि पशूनामुपतिष्ठन्ते नास्यापरूपमात्मं जायते उपयामगृहीतोऽसि प्रजापतये त्वा ज्योतिष्मते ज्योतिष्मन्तं गृह्णामि दक्षाय दक्षवृधे रातं देवेभ्यो अग्निजिह्वेभ्यस्त्वर्तायुभ्य इन्द्रज्येष्ठेभ्यो वरुणराजभ्यो वातापिभ्यः पर्जन्या आत्मभ्यो दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वापेन्द्रद्विषतो मनोपजिज्यासतो जह्यपयोनो रातीयति तञ्जहि प्राणाय त्वापानाय त्वाव्यानाय त्वासते त्वासते त्वाभ्यस्तौषधीभ्यो विश्वेभ्यस्त्वाभूतेभ्यो यतः प्रजा अक्षिद्रा अजायन्त तस्मै त्वा प्रजापतये विभूदावुन्ने ज्योतिष्मते ज्योतिष्मन्तं जुहोमि यां वा अध्वर्युश्च यजमानश्च देवतामन्तरितस्तस्या आवृश्येते प्राजापत्यन्दधिग्रहं गृह्णीयात् प्रजापतिः सर्वा देवता देवताभ्य एव निह्नुवाते ज्येष्ठो वा एष ग्रहाणां यस्यैष गृह्यते ज्येष्ठमेव गच्छति सत्त्वासां वा एतद्देवतानागं रूपं यदेष ग्रहो यस्यैष गृह्यते सत्त्वान्येवैनगं रूपाणि पशूनामुपतिष्ठन्ते उपयामगृहीतोऽसि प्रजापतये त्वा ज्योतिष्मते ज्योतिष्मन्तं गृह्णामीत्याह ज्योतिरेवैनगं समानानाङ्करोत्यग्निजिह्वेभ्यस्त्वर्तायुभ्य इत्याह एतावतीर्वै देवतास्ताभ्य एवैनगं सत्त्वाभ्यो गृह्णात्यपेन्द्रद्विषतो मन इत्याह
भ्रातृव्यापनुत्यै प्राणायत्वापानायत्वेत्याह प्राणानेव यजमाने दधाति तस्मै त्वा प्रजापतये विभूदावन्ने ज्योतिष्पते ज्योतिष्पन्तं जुहोमीत्याह प्रजापतिः सर्वा देवताः सर्वाभ्य एवैनं देवताभ्यो जुहोति आज्यग्रहं गृह्णीयात् तेजस्कामस्य तेजो वा आज्यं तेजस्व्येव भवति सोमग्रहं गृह्णीयात् ब्रह्मवर्चसकामस्य ब्रह्मवर्चसं वै सोमो ब्रह्मवर्चस्येव भवति दधिग्रहं गृह्णीयात् पशुकामस्योर्ग्वै दध्योर्पशव ऊर्जैवास्मा ऊर्जं पशूनवरुन्धे त्वे क्रतुमपि वृञ्जन्ति विश्वे द्विर्यदेते त्रिर्भवन्त्युमाः स्वादो स्वादीय स्वादुना सृजा समत ऊषुमधुमधुनाभियोधि उपयामगृहीतोऽसि प्रजापतये त्वाजुष्टं गृह्णाम्येषते योनिः प्रजापतये त्वा प्राणग्रहान् गृह्णात्येतावद्वा अस्ति यावदेते ग्रहास्तोमाश्छन्दागुंसि पृष्ठानि दिशो यावदेवास्ति तदवरुन्धे ज्येष्ठा वा एतान् ब्राह्मणाः पुरा विदामक्रन्तस्मात् तेषागुं सर्पादिशोऽभिजिता अभूवन् यस्यैते गृह्यन्ते ज्यैष्ठ्यमेव गच्छत्यभिदिशो जयति पञ्च गृह्यन्ते पञ्चदिशः सर्वास्वेव दिक्ष्वृध्नुवन्ति नव गृह्यन्ते नव वै पुरुषे प्राणाः प्राणानेव यजमानेषु दधति प्रायणीये चोदयनीये च गृह्यन्ते प्राणा वै प्राणग्रहाः प्राणैरेव प्रयन्ति प्राणैरुद्यन्ति दशमेहं गृह्यन्ते प्राणा वै प्राणग्रहाः प्राणेभ्यः खलु वा एतत् प्रजायन्ति यद्वामदेव्यं यो नेष्यवते दशमेहं वामदेव्यम् यो नेष्यवते यद्दशमेहं गृह्यन्ते प्राणेभ्य एव तत् प्रजानयन्ति प्रदेवं देव्या धिया भरता जातवेदसं हव्यानो वक्षदानुषक् अयमुष्यप्रदेवयुरुहोता यज्ञाय नीयते रथो नयोरभिवृतो घृणीवाञ्छेततित्मना अयमग्निरुरुष्यत्यमृतादिवजन्मनः सहसश्चित्सहीयान् देवो जीवातवे कृतः इडायास्त्वापदे वयन्नाभा पृथिव्या अधि जातवेदो निधि मह्यग्ने हव्याय वोढवे अग्ने विश्वेभिः स्वनीकदेवैरूर्नावन्तं प्रथमस्सीदयोनिम् कुलायिनं घृतवन्तगं सवित्रे यज्ञन्न यजमानाय साधु सीदहोतस्व उलोके चिकित्वान् सादया यज्ञगं सुकृतस्य योनौ देवावीर्देवान् हविषा यजास्यग्ने बृहद्यजमाने वयोधाः निहोता होतृषदने विदानस्त्वेषोदीदिवागम् असदत्सुदक्षः अदब्धव्रतप्रमतिर्वसिष्ठः सहस्रम्भरः शुचिजिह्वो अग्निः त्वन्दूतस्त्वमुनः परस्पास्त्वं वस्य आवृषभप्रणेता अग्ने तोकस्य नस्तने तनो नाम प्रयुच्छन्दीद्यद्बोधिगोपाः अभित्वा देव सवितरीशानं वार्याणां सदा वन्भागमीमहे महीद्यौः पृथिवी च न इमं यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः त्वामग्ने पुष्करादध्यथर्वाणि रमन्थत मूर्ध्वा विश्वस्य वाघतः समुत्वादध्यं ऋषिः पुत्र ईधे अथर्वणः पुत्रहनं पुरन्दरं समुत्वापाथ्यो वृषा समीधे दस्युहन्तमं धनञ्जयगं रणे रणे उत ब्रुवन्तु जन्तव उदग्निर्वृत्रहाजनि धनञ्जयो रणे रणे आयगं हस्तेन खादिनगं शिशुञ्जातन्न बिभ्रति इशामग्निग्स्वध्वरं प्रदेवं देववीतये भरतावसुवित्तमम् आस्वेयो नौ निषीदतु आजातं जातवेदसि प्रियगं शिशीतातिथिं स्यो न आगृहपतिम् अग्निना अग्निः समिध्यते कविर्गृहपतिर्युवा हव्यवाज्जुह्वा स्यः त्वग्गृह्यग्ने अग्निना विप्रो विप्रेण सन्सता सखा सख्या समिध्यसे तम्मर्जयन्त सुक्रतुं पुरो यावानमाजिषु स्वेषु क्षयेषु वाजिनम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ
ॐ युञ्जानः प्रथमं मनस्तत्त्वाय सविता धियः अग्निं ज्योतिर्निचाय्य पृथिव्या अध्याभरत् युक्त्वाय मनसा देवान् सुवर्यतो धिया दिवम् बृहज्योतिः करिष्यतः सविता प्रसुवातितान् युक्तेन मनसा वयं देवस्य सवितुः सवे सुवर्गेयाय शक्त्यै युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चितः विहोत्रा दधेवयुना विदेक इन्मही देवस्य सवितुः परिष्टुतिः युजे वां ब्रह्मपूर्व्यन्नमोभिर्विश्लोकायन्ति पथ्ये वसूरा आह शृण्वन्ति विश्वे अमृतस्य पुत्रा आये धामानि दिव्यानि तस्थुः यस्य प्रयाणमन्वन्य इद्ययुर्देवा देवस्य महिमानमर्चतः यः पार्थिवानि विममे स एतशोरजागंसि देवः सविता महित्वना देवसवितः प्रसुवयज्ञं प्रसुवयज्ञपतिं भगाय दिव्यो गन्धर्वः केतपूः केतन्नः पुनातु वाचस्पतिर्वाचमद्यस्वदातिनः इमन्नो देवसवितर्यज्ञं प्रसुवदे वायुवगं सखिविदगं सत्राजितं धनजितगं सुवर्जितं ऋचास्तोमगं समर्धय गायत्रेण रथन्तरं बृहद्गायत्रवर्तनि देवस्य तादवितुः प्रसवे अश्विनो अर्बाहुभ्यां पूष्णो हस्ताभ्यां गायत्रेण छन्दसा ददेङ्गिरस्वदभ्रिरसि नारिरसि पृथिव्याः सधस्थादग्निं पुरीष्यमङ्गिरस्वदाभरत्रैष्टुभेन त्वा छन्दसा ददेङ्गिरस्वद्बभ्रिरसि नारिरसि त्वया वयगं सधस्थ आग्निगं शकेम खनितुं पुरीष्यञ्जागतेन त्वा छन्दसा ददेङ्गिरस्वद्धस्त आधाय सविता बिभ्रदभृगिं हिरण्ययीं तया ज्योतिरजस्रमिदग्निं खात्वीन आभरानुष्टुभेन त्वा छन्दसा ददेङ्गिरस्वत् इमामगृह्णन् रशनामृतस्य पूर्व आयुषि विदथेषु कव्या तया देवाः सुतमा बभूवुरुतस्य सामन्सरमारपन्ति प्रतूर्तं वाजिन्नाद्रववरिष्ठामनुसंवतं दिवि ते जन्म परममन्तरिक्षेणाभिः पृथिव्यामधियोनिः युञ्जाथागं रासभं युवमस्मिन् यामे वृषन्वसु अग्निं भरन्तमस्मयुं योगे योगे तवस्तरं वाजे वाजे हवामहे सखाय इन्द्रमूतये प्रतुर्मन्नेह्यवक्रामन्नशस्ति रुद्रस्य गाणपत्यान्वयो भूरेहि उर्वन्तरिक्षमन्विः स्वस्ति गव्योतिरभयानि कृण्वन् पूष्णा सयुजा सह पृथिव्या सधस्थादग्निं पुरीष्यमङ्गिरस्वदच्छेष्यग्निं पुरीष्यमङ्गिरस्वदच्छेमोऽग्निं पुरीष्यमङ्गिरस्वद्भरिष्यामोऽग्निं पुरीष्यमङ्गिरस्वद्भरामः अन्वग्निरुषसामग्रमख्यदन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मीननुद्वा पृथिवी आतताना आगत्य वाज्यध्वनः सर्वामृधो विधूनुते अग्निगं सधस्थे महति चक्षुषा निचिकीषते आक्रम्य वाजिन् पृथिवीमग्निमिच्छरुचा त्वं भूम्या वृत्वाय नो ब्रूहि यतः खनामतं वयं यौस्ते पृष्ठं पृथिवी सधस्थमात्मान्तरिक्षगं समुद्रस्ते योनिः विख्याय चक्षुषा त्वमभितिष्ठ पृतन्यतः उत्क्राममहते सौभगायास्मादास्थानाद्रविनोदावाजिन् वयग्स्याम सुमतो पृथिव्या अग्निं खनिष्यन्त उपस्थे अस्याः उदक्रमेद्रविनोदावाज्यर्वाकः स लोकगं सुकृतं पृथिव्याः ततः खनेम सुप्रतीकमग्निगं सुवोरुहाणा अधिनाक उत्तमे अपो देवीरुपसृज मधुमतीरयक्ष्माय प्रजाभ्यः तासागस्थानादुज्जिहतामोषधयः सुपिप्पलाः जिघर्म्यग्निं मनसा घृतेन प्रतीक्ष्यन्तं भुवनानि विश्वा पृथुन्तिरश्चावयसा बृहन्तं यचिष्ठमन्नगं रभसंविदानम् आत्वा जिघर्मि वचसा घृतेन रक्षसा मनसा तज्जुषस्व मर्यश्री स्पृहयद्वर्णो अग्निर्नाभिमृशे तनुवाजर्हृषाणः परिवाजपतिः कविरग्निर्हव्यान्यक्रमीत् दधद्रत्नानि दाशुषे परित्वाग्ने पुरं वयं विप्रगं सहस्य धीमहि धृषद्वर्णं दिवे दिवे भेत्तारं भङ्गुरावतः त्वमग्नेद्युभिस्त्वमाशुषुक्षणिस्त्वमद्भ्यस्त्वमश्मनस्परि त्वं वनेभ्यस्त्वमोषधीभ्यः
त्वन्नृपते जायसे शुचिः देवस्य त्वा सवितुः प्रसवे एष्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् पृथिव्या सधस्थेऽग्निम् पुरीष्यमङ्गिरस्वत्खनामि ज्योतिष्मन्तन्त्वाग्ने सुप्रतीकमजस्रेण भानुनादीद्यानम् शिवम् प्रजाभ्यो हिगुंसन्तम् पृथिव्याः सधस्थेऽग्निम् पुरीष्यमङ्गिरस्वत्खनामि अपाम् पृष्ठमसि सप्रथा उर्वग्निम् भरिष्यदपरावपिष्ठम् वर्धमानम् मह आच पुष्करम् दिवो मात्रया वरिणा प्रथस्व शर्मचस्थो वर्मचस्थो अच्छिद्रे बहुले उभे यतस्वती संवसाथाम् भर्तमग्निम् पुरीष्यम् संवसाथागम् सुवर्विदा समीची उरसात्मना सर्वणः दहनं पुरन्दरं समुत्वापाख्यो वृषा समीधे दस्युहन्तमं धनञ्जयगं रणे रणे सीदहोतस्व उलोके चिकित्वान् सादया यज्ञगं सुकृतस्य योनौ देवावीर्देवान् हविषा यजास्यग्ने बृहद्यजमाने वयोधाः निहोता होतृषदने विदानस्त्वेषो दीदिवागम् असदत् सुदक्षः अदब्धव्रत प्रमतिर्वसिष्ठः सहस्रंभरः शुचिजिह्वो अग्निः सगंसीदस्व महागुम् असि शोचस्व देववीतमः विधूममग्ने अरुषम्मियेध्य सृज प्रशस्तदर्शतम् जनिष्वाहि जेन्यो अग्रे अह्नागम् हितो हितेष्वरुषो वनेषु दमे दमे सप्तरत्ना दधानोऽग्निर्होता निशसाद यजीयान् सन्ते वायुर्मातरिष्वा दधातूत्तानायै हृदयं यद्विलिष्टं देवानां यश्चरति प्राणथेन तस्मै च देवि वषडस्तु तुभ्यं सुजातो ज्योतिषा सह शर्म वरूथमासदः सुवः वासो अग्ने विश्वरूपगं संव्ययस्व विभावसो उदुतिष्ठस्वध्वरावानो देव्या कृपा दृशे च भासा बृहता सुशुक्वनिराग्नेया हि सुषस्तिभिः ऊर्ध्व ऊषुन ऊतये तिष्ठा देवो न सविता ऊर्ध्व वाजस्य सनिताय दञ्जिभिर्वाघद्भिर्विह्वयामहे स जातो गर्भो असि रोदस्योरग्ने चारुर्विभृत ओषधीषु चित्रः शिशुः परितमागस्यक्तः प्रमातृभ्यो अधि कनिक्रदद्गाः स्थिरो भव वीड्वङ्ग आशुर्भव वाज्यर्वन् पृथुर्भव सुषदस्त्वमग्नेः पुरीशवाहनः शिवो भव प्रजाभ्यो मानुषीभ्यस्त्वमङ्गिरः माद्या वा पृथिवी अभिषूषुचो मान्तरिक्षं मा वनस्पतीन् प्रैतुवाजीकनिक्रदन्नानदद्रासभः पत्वा भरन्नग्निं पुरीष्यं मापाद्यायुषः पुरा रासभो वाङ्कनिक्रदत्सुयुक्तो वृषनारथे सवामग्निं पुरीष्यमाशुर्दूतो वहादितः वृषाग्निं वृषणं भरन्नपाङ्गर्भगं समुद्रियम् अग्न आयाहि वीतय ऋतगं सत्यम् ओषधयः प्रतिगृह्णीताग्निमेतगं शिवमायन्तमभ्यत्र युष्मान्
व्यस्यन् विश्वा अमतीररातीर्निषीदन्नो अपदुर्मतिगं हनत् ओषधयः प्रतिमोदध्वमेनं पुष्पावती सुपिप्पलाः अयं वो गर्भऋत्विजः प्रत्नगं सधस्थमासदत् विपाजसा पृथुनाशोषुचानो बाधस्वद्विषो रक्षसो अमीवाः सुशर्मनो बृहतः शर्मणि स्यामग्नेरहगं सुहवस्य प्रणीतौ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेर्णाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः मित्रः सगं सृज्य पृथिवीं भूमिं च ज्योतिषा सह सुजातं जातवेदसमग्निं वै ईश्वानरं विभुम् अयक्ष्मायत्वासगं सृजामि प्रजाभ्यः विश्वे त्वा देवा वै ईश्वानराः सगं सृजन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् रुद्राः संभृत्य पृथिवीं बृहज्योतिः समीधिरे तेषां भानुरजस्र इच्छुक्रो देवेषु रोचते सगं सृष्टा वसुभिरुद्रैर्धीरैः कर्मण्यां मृदम् हस्ताभ्यां मृद्वीं कृत्वा सिनीबालीकरोतु तां सिनीबाली सुखपर्दासु कुरीरास्वौपशा सा तुभ्यमदिते मह ओखान् दधातु हस्तयोः मुखां करोतु शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं यथोपस्थे साग्निं बिभर्तु गर्भः मखस्य शिरोऽसि यज्ञस्य पदे स्थः वसवस्त्वा कृण्वन्तु गायत्रेण छन्दसाङ्गिरस्वत्पृथिव्यसि रुद्रास्त्वा कृण्वन्तु त्रैष्टुभेन छन्दसाङ्गिरस्वदन्तरिक्षमस्यादित्यास्त्वा कृण्वन्तु जागतेन छन्दसाङ्गिरस्वद्यौरसि विश्वे त्वा देवा वै ईश्वानराः कृण्वन्त्वानुष्टुभेन छन्दसाङ्गिरस्वद्दिशोऽसि ध्रुवासि धारयामयि प्रजागं राजस्पोषं गौपत्यगं सुवीर्यगं सजातानि यजमानायादित्यैरास्तास्यदितिस्ते बिलं गृह्णातु पाङ्क्तेन छन्दसा ददेङ्गिरस्वत् कृत्वा यसा महीमुखां मृण्मयी योनिमग्नये तां पुत्रेभ्यः सम्प्रायच्छददिति श्लपयानिति वसवस्त्वा धूपयन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वा धूपयन्तु त्रैष्टुभेन छन्दसाङ्गिरस्वदादित्यास्त्वा धूपयन्तु जागतेन छन्दसाङ्गिरस्वदिन्द्रस्त्वा धूपयत्वङ्गिरस्वद्विष्णुस्त्वा धूपयत्वङ्गिरस्वत् वरुणस्त्वा धूपयत्वङ्गिरस्वददितिस्त्वा देवी विश्वदेव्यावती पृथिव्या सधस्थे एङ्गिरस्वत्खनत्ववट देवानां त्वा पत्नीर्देवीर्विश्वदेव्यावतीः पृथिव्या सधस्थे एङ्गिरस्वद्दधतूखे धिषणास्त्वा देवीः विश्वदेव्यावतीः पृथिव्या सधस्थे एङ्गिरस्वत् अभीन्धतामुखे ज्ञास्त्वा देवीः विश्वदेव्यावतीः पृथिव्या सधस्थे एङ्गिरस्वच्छ्रपयन्तूखे वरूत्रयो जनयस्त्वा देवीर्विश्वदेव्यावतीः पृथिव्या सधस्थे एङ्गिरस्वत्पचन्तूखे मित्रैता मुखां पचैषामाभेदि एतान्ते परिददाम्यभित्यै अभीमां महिना दिवं मित्रो बभूव सप्रथाः उतश्रवसा पृथिवी मित्रस्य दर्शने धृतश्रवो देवस्य सानसिं द्युम्नं चित्रश्रवस्तमं देवस्त्वा सवितोद्वपतु सुपाणिस्वङ्गुरिः सुबाहुरुतशक्त्या अपद्यमाना पृथिव्याशादिश आपृण उत्तिष्ठ बृहते भवोर्ध्वातिष्ठध्रुवा त्वं वसवस्त्वाच्छृण्वन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वाच्छृण्वन्तु त्रैष्टुभेन छन्दसाङ्गिरस्वदादित्यास्त्वाच्छृण्वन्तु जागतेन छन्दसाङ्गिरस्वद्विश्वे त्वा देवा वै ईश्वानरा आच्छृण्वन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत्
समास्त्वाग्नऋतवो वर्धयन्तु संवत्सरा ऋषयो यानि सत्या सन्दिव्येन दीदिः रोचनेन विश्वा आभाहि प्रदिशः पृथिव्याः सञ्चेद्यस्वा अग्ने प्रचबोधयै नमुच्चतिष्ठ महते सौभगाय वाचरिषदुपसत्ताते अग्ने ब्रह्माणस्ते यशसः सन्तु मान्ये त्वामग्ने वृणते ब्राह्मणा इमे शिवो अग्ने संवरणे भवानः सपत्नः नो अभिमाति जिच्च स्वे गये जागृह्य प्रयुच्छन् इहैवाग्ने अधिधारया रयिं मा त्वा निक्रन् पूर्वचितो निकारिणः क्षत्रमग्ने सुयममस्तु तुभ्यमुपसत्ता वर्धतान्ते अनिष्टृतः क्षत्रेणाग्ने स्वायुः सगं रभस्व मित्रेणाग्ने मित्रधेये यतस्व सजातानां मध्यमस्था एधि राज्ञामग्ने विहव्यो दीदिहीह अतिनिहो अतिसृधोत्यचित्तिमत्यरातिमग्ने विश्वाह्यग्ने दुरिता सहस्वाथास्मभ्यगं सह वीरागं रयिन्दा आह अनाधृष्यो जातवेदा अनिष्टृतो विराडग्ने क्षत्रभृद्दीदिहीह विश्वा आशाः प्रमुञ्चन् मानुषीर्भियः शिवाभिरद्य परिपाहिनो वृधे बृहस्पते सवितर्बोधयै नगं सगंशितञ्चित् सन्तरागं सगंशिषाधि वर्धयैनं महते सौभगाय विश्व एनमनुमदन्तु देवाः अमुत्रभूयादधयद्यमस्य बृहस्पते अभिशस्ते रमुञ्चः प्रत्यौहतामश्विना मृत्युमस्माद्देवानामग्ने भिषजाशचीभिः उद्वयन्तमसस्परिपश्यन्तो ज्योतिरुत्तरं देवं देवत्रासूर्यमगन्मज्योतिरुत्तमम् ऊर्ध्वा अस्य समिधो भवन्त्यूर्ध्वा शुक्राशोचीगुष्यग्नेः द्युमत्तमा सुप्रतीकस्य सूनोः तनूनपादसुरो विश्ववेदा देवो देवेषु देवः पथ आनक्तिमध्वा घृतेन मध्वा यज्ञन्नक्षसे प्रीणानो नराशगुंसो अग्ने सुकृद्देवः सविता विश्ववारः अच्छायमेति शवसा घृतेनेडानो वह्निर्नमसा अग्निगृसृचो अध्वरेषु प्रयत्सु स यक्षदस्य महिमानमग्ने स ईमन्द्रासु प्रयसः वसुश्चेतिष्ठो वसुधातमश्च द्वारो देवीरन्वस्य विश्वे व्रता ददन्ते अग्नेः उरुव्यतसोधाम्नापत्यमानाः ते अस्य योषणे दिव्येन यो नावुषासा नक्ता इमै यज्ञमवतामध्वरन्नः दैव्या होतारा ऊर्ध्वमध्वरन्नोऽग्नेर्जिह्वामभिगृणीतं कृणुतन्न स्विष्टिं तिस्रो देवीर्बर्हिदेदगं सदन्त्विडा सरस्वती भारती महीगृणाना तन्नस्तुरीपमद्भुतं पुरुक्षुत्वष्टासु वीरम् राजस्पोषं विश्यतु नाभिमस्मे वनस्पते वसृजारराणस्मना देवेषु अग्निर्हव्यगं शमितासूदयाति अग्ने स्वाहा कृणुहि जातवेद इन्द्राय हव्यं विश्वे देवा हविरिदञ्जुषन्तां हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुतेम कस्मै देवाय हविषा विधेम यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम यस्येमे हिमवन्तो महित्वा यस्य समुद्रगं रसया सह ओं संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
यस्येमाः प्रदिशो यस्य बाहू कस्मै देवाय हविषा विधेम यं क्रन्दसी अवसातस्तभाने अभ्यैक्षेत मनसा रेजमाने यत्राधिसूर उदितौ व्येति कस्मै देवाय हविषा विधेम येन द्यौरुग्रा पृथिवी च दृढे येन सुवस्तभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम आपोहयन्महतीर्विश्वमायन् दक्षं दधाना जनयन्तीरग्निं ततो देवानां निरवर्ततासुरेकः कस्मै देवाय हविषा विधेम यश्चिदापो महिना पर्यपश्यद्दक्षं दधाना जनयन्तीरग्निं यो देवेष्वधि देव एक आसीत् कस्मै देवाय हविषा विधेम आकूतिमग्निं प्रयुजग् स्वाहा मनोमेधामग्निं प्रयुजग् स्वाहा चित्तं विज्ञातमग्निं प्रयुजग् स्वाहा वाचो विधृतिम् अग्निं प्रयुजग् स्वाहा प्रजापतये मनवे स्वाहाग्नये वैश्वानराय स्वाहा विश्वे देवस्य नेतुर्मर्तो वृणीत सख्यं विश्वे राज इषुध्यसिद्युम्नं वृणीत पुष्यसे स्वाहा मासुभित्था मासुरिषो दृगंहस्व पीडयस्वसु अम्बधृष्णुवीरयस्व ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा చుట్టరికములు ఈడు జోడులాయెను మీ ఎట్టి చుట్టరికములు వేడుకతో నీవు నీకే వెలసి తిరిపుడు ఈడు జోడులాయెను మీ ఎట్టి చుట్టరికములు వేడుకతో నీవు నీకే వెలసి తిరిపుడు ఈడు జోడులాయెను మీ ఎట్టి చుట్టరికములు పిలుచుక వచ్చి నీకు పీట వెట్టి విడమిచ్చి చెలివిన్న పములెల్లా చేసుకొనేను పిలుచుక వచ్చి నీకు పీట వెట్టి విడమిచ్చి చెలివిన్న పములెల్లా చేసుకొనేను చలరేగి నీవు నట్టె చిత్తము కరగి ఆకె తలపులో మెలగేవు తగు మీ ఇద్దరికి చలరేగి నీవు నట్టె చిత్తము కరగి ఆకె తలపులో మెలగేవు తగు మీ ఇద్దరికి ఈడు జోడులాయెను మీ
చేసి విందులెట్టి తమిరేచి చెనకి నిన్నొడబాటు చేసుకొనేను వినయాలు నీకు చేసి విందులెట్టి తమిరేచి చెనకి నిన్నొడబాటు చేసుకొనేను సనవిచ్చి నీ వందుకు సంతోషించి మరి ఈకే కను సన్న మెలగేవు కంటిని మీ పొందులు సనవిచ్చి నీ వందుకు సంతోషించి మరి ఈకే కను సన్న మెలగేవు కంటిని మీ పొందులు ఈడు జోడులాయెను నీ ఇట్టి చుట్టరికములు వేడుకతో నీవు నీకే వెలసి తిరిపుడు ఈడు జోడులాయెను మీ ఇట్టి చుట్టరికములు